ॐ श्रीशिवप्रदोषस्तोत्र अष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमसारम्, ब्रवीम्युपनिषद्धृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथा श्रुतिपुटैर्न पिबन्ति मूढास्ते, जन्म जन्मषु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घृषरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलाससैव भुवने त्रिजगज्जननि त्रिगौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लके शतमुखो वेणुं, दधत्पद्मजस्तालोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपयुर्देवा समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरामरवराप्सरसागणश्च येऽन्ये त्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हर्पाश्रुसस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाढ्याः। तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः, प्रतिगृहैर्वयो निन्येन दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि, तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। ॐ श्रीशिवप्रदोषस्तोत्र अष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमसारम्, ब्रवीम्युपनिषद्धृदयं ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे, येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथा श्रुतिपुटैर्न पिबन्ति मूढास्ते, जन्म जन्मषु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घृषरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलाससैव भुवने त्रिजगज्जननि त्रिगौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ, देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लके शतमुखो वेणुं, दधत्पद्मजस्तालोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपयुर्देवा समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये
देवं मृडानीपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरामरव राप्सरसागणश्च येऽन्ये त्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषशमये हर्पास्त्रसस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्येन दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। ॐ श्री शिव प्रदोष स्तोत्र अष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारम् ब्रवीम्युपनिषद्धृदयं ब्रमीमि संसारमुल्बणमशारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत्कथा श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मषु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घृषरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके कैलाससैव भुवने त्रिजगज्जननित्रे गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लके शतमखो वेणुं दधत्पद्मजस्तालोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः सान्द्रमृदङ्गवादनपयुर्देवा समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरामरव राप्सरसागणश्च येऽन्ये त्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हर्पास्त्रसस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्येन दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। ॐ श्री शिव प्रदोष स्तोत्र अष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारम् ब्रवीम्युपनिषद्धृदयं ब्रमीमि संसारमुल्बणमशारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत्कथा श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मषु भवन्ति नरा दरिद्राः
ये वै प्रदोषशमये परमेश्वरस्य कुर्वन्त्यनन्यमनसाम् घृषरोजपूजाम् नित्यम् प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलाससैव भुवने त्रिजगज्जननि त्रिगौरीम् निवेश्य कनकाचितरत्नपीठे नृत्यम् विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषशमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लके सतमखो वेणुम् दधत्पद्मजस्तालोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपयुर्देवा समन्तास्थिताः सेवन्ते तमनुप्रदोषशमये देवम् मृडानीपातम्। गन्धर्वयक्षपतगौरगसिद्धसाध्व विद्याधरामरवराप्सरसागणश्च यैने त्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषशमये हर्पास्त्रसस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाढ्याः। तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयोनिन्येन दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थम् शरणाम् यातु शङ्करम्। ॐ श्री शिव प्रदोष स्तोत्र अष्टकम्। सत्यम् ब्रवीमि परलोकहितम् ब्रवीमसारम् ब्रवीम्युपनिषद्धृदयम् ब्रवीमि संसारमुल्बणमसारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशम् समये प्रदोषे येनाचितम् शिवमपि प्रणमन्ति चान्ये। एतत्कथा श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मषु भवन्ति नरा दरिद्राः। ये वै प्रदोषशमये परमेश्वरस्य कुर्वन्त्यनन्यमनसाम् घृषरोजपूजाम् नित्यम् प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलाससैव भुवने त्रिजगज्जननि त्रिगौरीम् निवेश्य कनकाचितरत्नपीठे नृत्यम् विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषशमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लके सतमखो वेणुम् दधत्पद्मजस्तालोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपयुर्देवा समन्तास्थिताः सेवन्ते तमनुप्रदोषशमये देवम् मृडानीपातम्। गन्धर्वयक्षपतगौरगसिद्धसाध्व विद्याधरामरवराप्सरसागणश्च यैने त्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषशमये हर्पास्त्रसस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाढ्याः। तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः
प्रतिगृहेर्वयोनिन्येन दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। ॐ श्री शिवप्रदोष स्तोत्र अष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमसारम् ब्रवीम्युपनिषद्धृदयं ब्रवीमि संसारमुल्बणमशारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथा श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मषु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घृषरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलाससैव भुवने त्रिजगज्जननि त्रिगौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लके सतमखो वेणुं दधत्पद्मजस्तालोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता। विष्णुः सान्द्रमृदङ्गवादनपयुर्देवा समन्तास्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरामरवराप्सरसागणश्च येऽन्ये त्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हर्पाश्रुसस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाढ्याः। तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः। एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयोनिन्येन दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम्। ॐ श्री शिवप्रदोष स्तोत्र अष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीमसारम् ब्रवीम्युपनिषद्धृदयं ब्रवीमि संसारमुल्बणमशारमवाप्य जन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथा श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मषु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घृषरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्त इहैव लोके। कैलाससैव भुवने त्रिजगज्जननि त्रिगौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लके सतमखो वेणुं
दधत्पद्मजस्तालोन्निद्रकरो रमा भगवती गेयप्रयोगान्विता विष्णुः शान्द्रमृदङ्गवादनपयुर्देवा समन्तास्थिताः सेवन्ते तमनुप्रदोषशमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरामरवराप्सरसागणश्च येऽन्ये त्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषशमये हर्पास्त्रसस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाढ्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुराधिनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहेर्वयो निन्येन दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्थे द्विजभामिनि तद्दोषपरिहारार्थं शरणां यातु शङ्करम्।